ॐ मृणाय नमः ॐ पशुपतये नमः ॐ देवाय नमः श्री तो गणेशा तो श्री गुरभ्यो नम हरि तद सयो भूप् ममता तुधिष्ठि प्राचलिप्राह विदृश्यम संग्रह आदि उपमुवाच ब्रह्म प्रोक्शि प्रोक् वेद वेदांग सवै

वक्ष्ये यनुपुल श्रेष्ठ शृणुष्वा वहितो मम मनयैरम् भवन्देवम् भक्तस्त्वम् परमेश्वरम् तेन तेषावयिष्यामि यत्तद्ब्रह्म सनातनम् न शक्यम् विस्तरात् कृत्स्नम् भक्तुम् सद्गस्य केनचित् युक्तेनापि विभूतीनामपि वर्ष शतैरपि यस्यादिर्मध्यवन्दम् च सुरैरपि न गम्यते तस्तस्य शत्रुलात् वक्तुम् गुणाङ्कात्न्येन माघव किन्तु देवस्य महदस् संक्षिप्तार्थ पदाक्षरम्